హాయ్ అండి. అందరూ బాగున్నారా? మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. మందారకల్పహరిచందన పారిజాత మధ్యే శశాంకమణిమండిత వేది సంస్థే అర్ధేందుమౌలిసులలాట షడర్థనేత్రే భిక్షాం ప్రదేహి గిరిజే క్షుదితాయ మహ్యం केयूरहारकटाङ्गदकर्णपूरे काञ्चिकलापमणिकान्तलसत्तुकूले दुग्धान्नपात्रवरकाञ्चन दर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् आलीकदम्बपरिसेवितपार्श्वभागे शक्रादिभिमुकुलिताञ्जलिभिः पुरसात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् गन्धर्वदेव ऋषिनारदा कौशिकात्रिव्यासां वरीशकलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमाङ्गम सूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् लीलावचांसि तव देवी ऋगादिवेदाः सृष्ट्यादि कर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् शब्दात्मिके शशिकलाभरणार्तदेहे शम्भोरुरस्थलनिकेतननित्यवासे दारिद्र्यदुःखभयहारिणी का त्वदन्या भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् सन्ध्यात्रये सेव्यमाने स्वाहा स्वदामि पितृदेव गणार्तिहन्त्री जायासुता परिजनातिथयोन्नकामा भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् अम्बत्वदीयचरणाम्बुजसंश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दं भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रं कामाक्षि रक्षितजगत्त्रितयेन्नपूर्णे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् भक्त्या पठन्ति गिरिजादशकं प्रभाते मोक्षार्थिनो बहुजनाः प्रदितोन्नकामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसि सितानि
इति श्रीशङ्कराचार्य विरचितमु अन्नपूर्णादेवी स्तोत्रं सम्पूर्णम्। मन्दारकल्पहरिचन्दनपारिजातमध्ये शशाङ्कमणिमण्डितवेदिसंस्थे अर्धेन्दुमौलिसुललाटषडर्थनेत्रे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। केयूरहारकटाङ्गदकर्णपूरे काञ्चिकलापमणिकान्तलसत्तुकूले दुग्धान्नपात्रवरकाञ्चन दर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। आलीकदम्बपरिसेवितपार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरसात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। गन्धर्वदेवऋषिनारदा कौशिकात्रिव्यासाम्बरीशकलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमागम सूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। लीलावचांसि तव देवी ऋगादिवेदाः सृष्ट्यादि कर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यम्। भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। शब्दात्मिके शशिकलाभरणार्तदेहे शम्भोरुरस्थलनिकेतननित्यवासे दारिद्र्यदुःखभयहारिणी का त्वदन्या। भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। सन्ध्यात्रये सेव्यमाने स्वाहा स्वदामि पितृदेव गणार्तिहन्त्री जायासुता परिजनातिथयोन्नकामा। भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे मां। भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। अम्बत्वदीयचरणाम्बुजसंश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दं। भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रं कामाक्षि रक्षितजगत्त्रितयेन्नपूर्णे। भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। भक्त्या पठ
वदन्ति गिरिजादशकं प्रभाते मोक्षार्थिनो बहुजनाः प्रदितोऽन्नकामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतला सुतरां मनसेप्सितानि इति श्रीशङ्कराचार्य विरचितमु अन्नपूर्णादेवी स्तोत्रं सम्पूर्णम्। मन्दारकल्पहरिचन्दनपारिजातमध्ये शशाङ्कमणिमण्डितवेदिसंस्थे अर्धेन्दुमौलिसुललाटषडर्धनेत्रे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् केयूरहारकटाङ्गदकर्णपूरे काञ्चिकलापमणिकान्तलसत्तुकूले दुग्धान्नपात्रवरकाञ्चन दर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् आलीकदम्बपरिसेवितपार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरसात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् गन्धर्वदेव ऋषिनारदा कौशिकात्रिव्यासां वरीशकलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमाङ्गम सूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् लीलावचांसि तव देवी ऋगादिवेदाः सृष्ट्यादि कर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् शब्दात्मिके शशिकलाभरणार्तदेहे शम्भोरुरस्थलनिकेतननित्यवासे दारिद्र्यदुःखभयहारिणी का त्वदन्या भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् सन्ध्यात्रये सेव्यमाने स्वाहा स्वदामि पितृदेव गणार्तिहन्त्री जायासुता परिजनातिथयोन्नकामा भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् अम्ब त्वदीयचरणाम्बुजसंश्रयेण ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दं भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्
एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रं कामाक्षि रक्षितजगत्त्रितयेन्नपूर्णे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यं। भक्त्या पठन्ति गिरिजादशकं प्रभाते मोक्षार्थिनो बहुजनाः प्रदितोऽन्नकामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतला सुतरां मनसेप्सितानि। इति श्रीशङ्कराचार्य विरचितमु अन्नपूर्णादेवी स्तोत्रं सम्पूर्णम्। मन्दारकल्पहरिचन्दनपारिजातमध्ये शशाङ्कमणिमण्डितवेदिसंस्थे अर्धेन्दुमौलिसुललाटषडर्धनेत्रे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। केयूरहारकटाङ्गदकर्णपूरे काञ्चिकलापमणिकान्तलसत्तुकूले दुग्धान्नपात्रवरकाञ्चन दर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। आलीकदम्बपरिसेवितपार्श्वभागे शक्रादिभिः मुकुलिताञ्जलिभिः पुरसात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। गन्धर्वदेवऋषिनारदा कौशिकात्रिव्यासां वरीशकलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमागम सूक्तमन्त्रैर्भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। लीलावचांसि तव देवी ऋगादिवेदाः सृष्ट्यादि कर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थलनिकेतननित्यवासे दारिद्र्यदुःखभयहारिणी का त्वदन्या भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। सन्ध्यात्रये सेव्यमाने स्वाहा स्वदामि पितृदेव गणार्तिहन्त्री जायासुताः परिजनातिथयोन्नकामा भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। सद्भक्तकल्पलतिके भुवनैकवन्द्ये भूतेश हृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम्। अम्ब त्वदीयचरणाम्बुजसंश्रयेण
ब्रह्मादयोऽप्यविकलां श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दं भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रं कामाक्षि रक्षितजगत्त्रितयेन्नपूर्णे भिक्षां प्रदेहि गिरिजे क्षुदिताय मह्यम् भक्त्या पठन्ति गिरिजादशकं प्रभाते मोक्षार्थिनो बहुजनाः प्रदितोऽन्नकामाः प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरां मनसेप्सितानि इति श्रीशङ्कराचार्य विरचितमु अन्नपूर्णादेवी स्तोत्रं सम्पूर्णम्। मन्दारकल्पहरिचन्दनपारिजातमध्ये शशाङ्कमणिमण्डित